प्रतिष्ठायाम् अस्यां शुभतिथौ श्रीभगवदाज्ञाय भगवत्कैङ्कर्यरूपं श्रीमन्नारायणप्रीत्यर्थं श्रीभोगश्रीनिवाससमेत श्रीपद्मावती दिव्यश्रीचरणारविन्दयो राजराष्ट्र अभिवृद्ध्यर्थं लोकक्षेमाभिवृद्ध्यर्थं सर्वेषां महाजनानां क्षेमश्रेयवीर्यविजयारोग्य अष्ट ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विलफलपुरुषार्थसिद्ध्यर्थम् इष्टकाम्यार्थसिद्ध्यर्थं मनोवाञ्छदाबलपुण्यबलसिद्ध्यर्थं राजद्वारि सर्वकार्यानुकूलसिद्ध्यर्थं श्रीपद्मावती परिपूर्णकटाक्षसिद्ध्यर्थं श्रीपद्मावती दिव्यश्रीचरणारविन्दयोः प्रातःकाल कल्याणोत्सवांग आचार्यमुखेन कारयिष्ये। पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। ನಮಃ ಪದ್ಮಾವತಿ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ವೈಭವದಿಂದ ವಿಶೇಷವಾದ ರೀತಿಯಲ್ಲಿ ಪಾಂಚರಾತ್ರ ಆಗಮ ಹೇಳಿದ ವಿಧಿವಿಧಾನಗಳನ್ನು ಅನುಸರಿಸುತ್ತಾ ಆಚರಿಸಲ್ಪಡ್ತಾ ಇದೆ. ಇಂತಹ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ ತಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಆದರದ ಸ್ವಾಗತ ಸುಸ್ವಾಗತ. ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಬಂದ ಭಕ್ತರಿಂದ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸಿದ್ದಾರೆ. ಸಂಕಲ್ಪದ ನಂತರ ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿಗಾಗಿ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮ. ಆ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮವನ್ನು ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನ ಆರಾಧನೆಯೊಂದಿಗೆ ಆರಂಭ ಮಾಡಿರುವಂತಹದ್ದು. ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನೆಗೆ ಸ್ವಸ್ತಿ ಪುಣ್ಯಾಹ ವಾಚನೆ ಎಂಬ ಹೆಸರು ಕೂಡ ಇರುವಂತಹದ್ದಾಗಿದೆ. ಇಂತಹ ಸ್ವಸ್ತಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮ ಪರಿಸಮಾಪ್ತಿಯಾಗ್ತಾ ಇದ್ದಂತೆಯೇ ನಾವೆಲ್ಲರೂ ಕೂಡ ತಾಯಿಯ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ರಕ್ಷಾಬಂಧನ ಅನ್ನುವ ಕೈಂಕರ್ಯವನ್ನು ವೀಕ್ಷಿಸುತ್ತೇವೆ. ಸ್ವಾಮಿಯ ಬಲಗೈಗೆ ಕಂಕಣವನ್ನು ಕಟ್ತಾರೆ, ಹಾಗೂ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೆ ಕಂಕಣವನ್ನು ಕಟ್ಟುವಂತಹದ್ದು. ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಯಜ್ಞೋಪವೀತವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡುತ್ತಾರೆ. ತದನಂತರ ಬಹಳ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಕನ್ಯಾದಾನ ಕೈಂಕರ್ಯ, ತಾಯಿಗೂ ಭಗವಂತನಿಗೂ ಸೇರುವಂತೆ ಉದ್ದವಾದಂತಹ ಪುಷ್ಪಮಾಲೆಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಮಧ್ಯದಲ್ಲಿ ತೆಂಗಿನಕಾಯಿಯನ್ನಿರಿಸಿ ಕೈಯಲ್ಲಿ ಮಂತ್ರಾಕ್ಷತೆ ಹಿಡಿದು ಮಂತ್ರಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ಕಟ್ಟಕಡೆಯಲ್ಲಿ ಕ್ಷೀರದಿಂದ ಅಭಿಷೇಕವನ್ನು ಆಚರಿಸಿ ಆ ಪುಷ್ಪಮಾಲೆಯನ್ನು ತಾಯಿಯ ಸಿಂಹಾಸನಕ್ಕೆ ಅರ್ಪಿಸುತ್ತಾರೆ. ಬಹಳ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಅಗ್ನಿ ಪ್ರತಿಷ್ಠೆ ಅನ್ನುವಂಥ ಕಾರ್ಯಕ್ರಮವನ್ನು ತದನಂತರ ನಡೆಯುತ್ತದೆ. ಅಗ್ನಿ ಪ್ರತಿಷ್ಠೆಯ ನಂತರ ಬಹಳ ಉತ್ತಮವಾದ ರೀತಿಯಲ್ಲಿ ಭಕ್ತರನ್ನೆಲ್ಲರನ್ನೂ ಕೂಡ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವಂತೆ ಪ್ರಚೋದಿಸುತ್ತಾ ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯ ಪೂಜೆ ಎನ್ನುವ ಕಾರ್ಯಕ್ರಮ ನಡೆದು ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕೊಳ್ಳಿಗೆ ಮಾಂಗಲ್ಯವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತಾರೆ. ಮಾಂಗಲ್ಯ ಧಾರಣೆ ಅನ್ನತಕ್ಕಂತಹ ಕೈಂಕರ್ಯ, ಕರ್ಪೂರ ನೀರಾಜನ, ಮಾಲಾ ಪರಿವರ್ತನ, ಅಕ್ಷತಾರೋಪಣ, ಈ ಎಲ್ಲ ಕೈಂಕರ್ಯಗಳನ್ನು ನಾವು ವೀಕ್ಷಿಸಲಿದ್ದೇವೆ. ಅದ್ಭುತವಾದ ರೀತಿಯಲ್ಲಿ ವೇದ ಪಂಡಿತರು ವೇದ ಮಂತ್ರಗಳ ಪಾರಾಯಣವನ್ನು ಮಾಡ್ತಾ ಇರ್ತಾರೆ. ವೇದ ಪಾರಾಯಣ ಪ್ರಿಯನನ್ನು ಸ್ತುತಿಸ್ತಾ ಇರ್ತಾರೆ. ಆ ವೇದ ಪಾರಾಯಣವನ್ನು ಕೇಳುತ್ತಾ ನಾವೆಲ್ಲರೂ ಕೂಡ ಧನ್ಯರಾಗ್ತೇವೆ. ಶ್ರವಣ ರೂಪವಾದ ಭಕ್ತಿಯನ್ನು ಮಾಡುತ್ತಾ ಭಗವತಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಹಾಗೂ ಶ್ರೀನಿವಾಸ ದೇವರ ಕಲ್ಯಾಣೋತ್ಸವವನ್ನು ವೀಕ್ಷಿಸುತ್ತಾ ಕೃತಕೃತ್ಯರಾಗೋಣ. ನಮಃ ಇದಂ ಬ್ರಹ್ಮ ಪುಣೇಮಹೇ ವೈಶ್ವದೇವಿ ಪುನತಿ ದೇವ್ಯಾಗಾತ್ ಯಸ್ಯೈ ಭಕ್ವೇ ಸ್ತನುವೋ ವೇದ ಪೃಷ್ಠಾಃ
तया मदन्तः सधमाद्येषु वयज्ञस्यामपतयोरयीणाम् वैश्वानरो रश्मिभिर्मा पुनातु पादप्राणेन शिरोमयो भोः या वा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनेताम् बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनीमहे यः पावमानेरध्येति ऋषिभिः सम्भृतगम् रसम् सर्वगम् सपूतमश्नाति सदितम् मातरिश्वना पावमानेर्यो अध्येति ऋषिभिः सम्भृतगम् रसम् तस्मै सरस्वती दुहे क्षीरगम् सर्पिर्मधूदकम् पावमाने स्वस्तयनेः सुदुघाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगम् हितम् पावमानेर्दिशन्तु नः इमम् लोकमथो अमुम् कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्तयनेः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगम् हितम् येन देवाः पवित्रेण आत्मानम् पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यम् पवित्रम् शतोद्यामकम् हिरण्मयम् तेन ब्रह्मविदो वयम् पूतम् ब्रह्म पुनेमहे इन्द्रः सुनीते सह मा पुनातु सोमस्वस्त्या वरुणः समेत्य यमो राजा प्रवृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः अस्मन्नोर्जम् पर्वतेषु श्रियानामध्य ओषधेभ्यो वनस्पतिभ्यो अधिसम्भृतम् पयाः कार्णयिषमोर्जम् दत्तमरुतः सग्निर्राणा अश्मग्गस्ते क्षुण्मये तवोर्ग्यम् विष्मस्तन्ते सुगृच्छतो इमामे अग्न इष्टगाधेन वसन्त्वेका दश च शतञ्च सहस्रञ्च सहस्रञ्चायुतञ्च नियुतञ्च अर्बोदञ्च न्यर्बोदञ्च समुद्रश्च मध्यञ्चान्तश्च परार्धश्च एतामे अग्न इष्टगाधेन वसन्त्वमुत्र मुष्मिः लोके ऋतवस्थरता वृधा ऋतुष्ठास्थारता वृधाः घृतश्च्युतो मधुश्च्युतो विराजो नाम कामदुग अक्षेयमाणाः समुद्रस्य त्वावकयाग्नेपर्ययामसे पावको अस्मभ्यग्ने शिवो भव हिमस्य त्वा जरायुणाग्नेपर्ययामसे पावको अस्मभ्यग्ने शिवो भव उपज्मन्नोपवेतसेवतरनदेष्वाम् अग्ने पित्तमपामासि मण्डो गिताभिरागये सेमन्नो यज्ञम्बा भगवहर्नग् शिवङ्ग्रधे अपामिदन्ययनग् समुद्रस्य निवेशनम् अन्याग्नस्ते अस्मत्ता बन्धुहेतयः पावको अस्मभ्यग् शिवो भव अग्नेः पावकरोचुषा मन्द्रया देवजिह्वया आदेवान् वक्षि यक्षि च स नः पावकदे दिवोऽग्ने देवा इहावः
उपयज्ञ हविश्च नः पावकयायश्चितयन्त्या कृपाक्षामन्वरुच उषसो न भानुना तोर्वन्नया मन्नेतशस्य नोरण आयो घृणेन तदृषणो अजराः नमस्ते हरसे शोचिषे नमस्ते अस्त्वक्षुषे अन्याग्नस्ते अस्मत्तापन्दहेतयः पावको अस्मभ्यग्न शिवो भव नृषदेवेळप्सुषदेवेड् बर्हिषदेवेड् पानसदेवेड् स्वर्विदेवेड् ये देवा देवानां यज्ञियाः नाग संवत्सरेणमुपभागमासते आहुतादो हविषो यज्ञ अस्मिन् स्वयं पिबन्तु मधुनो घृतस्य ये देवा देवेष्वधिदेवत्वमायन्य ब्रह्माणः पुर एतारो अस्य येभ्यो नरते पवते धाम किञ्चन नते दिवो न पृथिव्या अधिष्णुषो प्राणदा अपानदा व्यानदा वर्चोदा परिबोधाः अन्याग्नस्ते अस्मत्तापन्दहेतयः पावको अस्मभ्यग्न शिवो भव अग्नस्तिग्मेन शोचिषाया सद्विश्वन्यत्रिणम् अग्निर्नो वनुते रयम् य इमा विश्वा भुवनानि जह्वदिषर्होतान्यसेदत् पितानाः स आशिषा द्रवेणमिच्छवान प्रथमच्छदवाराव आविवेश यज्ञस्वेदासेदधिष्ठानमारम्भाणं कथमस्वेत्कथासेद यतो भूमिं जनयन् विश्वकर्मा विद्यामौर्णोन्महिना विश्वचक्षाः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्मात् सम्बाहुभ्यां धमति सम्पतत्रैर्द्याव भूमे जनयन्नेव एकः यज्ञस्वेत्मनङ्ग उष वृक्ष आशयतो यावा पृथिवीनिष्टतक्षुः मनीषिणो मनसा पृच्छते दुदद्यदद्यतिष्ठत् भुवनानि धारयन् याते धामानि परमाणि यावमाया मध्यमा विश्वकर्मन्नुते मा शिक्षा सखेभ्यो हविषस्वधाव स्वययजस्व तन्वं रधानः वाचस्पतिं विश्वकर्माणमूतये मनोजुवं वाजे अद्याहुवेम स नो विश्वानि हवनानि जोषत् विश्वशम्भोरवसे साधुकर्मा विश्वकर्मन् हविषा वावृधानस्वयं यजस्व पृथिवे मुतद्याम् मुह्यं त्वन्ये अभितः सपत्ना इहास्माकं मघवा सूर्यरस्तु विश्वकर्मन् हविषा वर्धनेन प्रातरमिन्द्रमकृणोरयुध्यम् तस्मै विषः समानमन्दपूर्वेरयमुग्रो विहव्यो यथा सत् चक्षुषः पिता मनसा हि धीरो घृतमेन अजनन्नं नामाने यदेदन्ता अददृगन्धपूर्व आदित्या वा
पृथिवी अप्रथिताम् विश्वकर्मा विमानात् विहाय धाता विधाता परमोद संवृग तेषामिष्टानि समिषामदन्ते यत्र सप्तर्षीन् पर एकमाहुः यो नः पिता जनिता यो विधाता धामानि वेदभुवनानि विश्वा यो देवानां नामधा एक एव तज्ञसम्प्रश्नं भुवनायन्त्यन्या त आयजन्तद्रवेणज्ञ समस्मार्षयः पूर्वे जरितारो न भूणाम् असोर्ते सोर्ते रजसि निषत्ते ये भूतानि समकृण्वन्निमाने परो दिवा पर एण पृथिव्या परो देवेभिरसोरैर्यदस्ति काज्ञस्वद्गर्भं प्रथमं दध्र आपो यत्र देवाः समपश्यन्त पूर्वे तमेद्गर्भं प्रथमं दध्र आपो यत्र देवाः समगच्छन्त विश्वे अजस्य नाभा अध्येकमर्पेत यस्मिन् विश्वानि भुवनानि तस्थः न तं वेदाथय इमा जजानान्यद्विष्माकमन्तरं बभूव निहारेण प्रावृता जल्प्या जासुतृपा उग्धशासश्चरन्ते विश्वकर्मा ह्यजनिष्टदेव आदिद्गन्धर्वो अभवत् द्वितीयः पिता जनितौषधीनामपाङ्गर्भं व्यादधात् पुरुत्र शुश्रिषनो वृषभो न भीमो घनक्षोभनश्चर्ष हीनाम् संक्रन्दनो निमिष एकवीरशतज्ञसेना अजयः साकमिन्द्रः संक्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तत्साहध्वं युधो नर इषो हस्तेन वृष्णा स इषो हस्ते सनेशङ्गभर्वाशी सज्ञस्रष्टा स युध इन्द्रो गणेन सज्ञस्रष्टजत्सो मपाबाहुषद्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षोः मित्राम् अपबाधमानः प्रभञ्जन् सेनाः प्रवृणो युधाजयन् अस्माकमेध्यविता प्रधानाम् बलविज्ञायस्थवीरः प्रवेरः सहस्वान् वाजे सह मान उग्रः अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित् गोत्रभिदं गोविदं वज्रबाहुञ्जयन्त मज्मप्रमृणन्दमोजसा इमग्स जात अनो वीरयध्वमिन्द्रज्ञ सखायो अनो सज्ञरभध्वम् अभिगोत्राणि सहसा गाहमानोदयो वीर शतमन्योरिन्द्रः दुश्चवनः प्रतनाशाल युध्योऽस्माकज्ञ
सेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुरयेदु सोमाः देवसेनानामभिभञ्जतेनान् जयन्तेनां मरुतो यन्त्वग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञा आदित्यानां मरुताग्निशर्ध उग्रम् महामानसां भुवनच्यवानां घोषो देवानां जयतामुदस्थात् उद्धर्षयमघवन्नायोधान्युत्सत्त्वानां मामकानां मनाज्ञसे उद्भ्रद्रहन् वाजिनां वाजिनान्युद्रथानां जयतां यन्तु घोषाः अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या इषवस्ता जायन्तो अस्माकं वीरा उत्तरे भवन्तस्मा ओ देवा अवगाहवेषु अमेषां चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्येपरेः अभिप्रेहि निर्दाहृत्स्वशोके रन्धेनामित्रास्तमासा सचन्दाम् अवसृष्टा परापदशरव्ये ब्रह्मसग्शिते यच्छामित्रान् प्रपद्यस्व मामेषां कञ्च नोच्छेषः प्रेता जयता नर इन्द्रो वः शर्म यच्छतो उग्रावसन्तो बाहवो नाधृष्या यथा सथा असौ यासेनाः मरुतः परेषामभ्यैतेन ओजसा स्पर्धमाना ताङ्गोह ततमसा पौव्रतेन यथा मे अन्यन्न जानन् यत्र बाणाः सम्पतन्ति कुमारावेशिखा एव तन्न इन्द्रो बृहस्पतिरदिति शर्म यच्छतु विश्वाः शर्म यच्छतु मर्माणि ते वर्मणाच्छादयामि सोमस्त्वाराजा मृते नानुवस्ताम् पुरोर्वरीयो वरीवस्कृणोतु ययं तन्त्वानो देवा मदन्तु उदेनमुत्तरान्नयाग्ने घृतेनाहुत रायस्पोषेण सग्सृज प्रजया च बहुकृधि इन्द्रे मं प्रातरान्नायस जातनामसद्वसि समेनं वर्चसा सृज देवानां भागदा असत् यस्या कुर्मो गृहे हविस्तमग्नवर्धयत्वम् तस्मै देवा अधिब्रवन्नयञ्च ब्रह्मणस्पतिः उदुत्वा विश्वे देवा अग्ने भरन्तु चित्तेभिः स नो भव शिवस्त्वग्न सुप्रतीको विभावसः पञ्चदिशो देवेर्यज्ञमवन्तु देवी रपामतिन्दुर्मतिं बाधमानः रायस्पोषे यज्ञपतिमा भजन्ते रायस्पोषे अधियज्ञो अस्थात् समेध्ये अग्ना अधिमामहान उग्धपत्रयेभ्यो गृभीतः
तप्तं घर्मं परिगृह्य यजन्तोर्जा यद्यज्ञमयजन्त देवाः देव्याय धर्त्रे जोष्ट्रे देवश्रीः श्रीमणशतपयोः परिगृह्य देवा यज्ञमायन् देवा देवेभ्यो अध्वर्यन्तो अस्थोः वेदज्ञः विश्रमिता वेदज्ञः विश्रमितज्ञः शमिता यजध्ये तुरीयो यज्ञो यत्र हव्यमेति ततो वागा आशिषो नोजुषन्ताम् सूर्यरश्मिर्हरिकेशः पुरस्तात् सविता ज्योतिरुदयाम् अजस्रम् तस्य पूषा प्रसवे याति विद्वान् सम्पश्यन् विश्वभुवनानि गोपाः विमान एष दिवो मध्य आस्त आपप्रिवान् रोदसी अन्तरिक्षम् स विश्वाचेरभिचष्टे घृताचेरन्तर पूर्वमपरञ्च केत्वम् उक्षासमुद्रो अरुणस्वपर्णः पूर्वस्य योनिं पितुराविवेश मध्ये दिवो निहितः पृष्णिरश्मा विचक्रमे रजसस्पात्यन्तौ इन्द्रं विश्वा अविवृधन् समुद्रव्य च सङ्गिराः रथेतमग्नारथेनां वाजानाज्ञ सत्पतिं पतिम् देवहोर्यज्ञ आच वक्षत्स्वं नहोर्यज्ञ आच वक्षत् यक्षादग्निर्देवो देवा आच वक्षत् वाजस्य मा प्रसव उद्ग्राभेणोदग्रभेत् अधा सपत्नानिन्द्रो मे निग्राभेणाधरां अकः उद्ग्राभञ्च निग्राभञ्च ब्रह्म देवा अविवृधन् अधा सपत्नानिन्द्राग्नि मे विशोचेनान् यस्य ताम् क्रमध्वमग्निनानाकमुख्यज्ञहस्तेष बिभ्रतः दिवस्पृष्टज्ञस्वर्गत्वा मिश्रा देवेभिराध्वम् प्राचे मनोप्रदिशं ब्रेहि विद्वानग्नेरग्ने पुरो अग्निर्भवेह विश्वा आशादीद्या नो विभाह्योर्जन्म धेहि द्विपदे चतुष्पदे पृथिव्या अहमुदन्तरिक्षमारोह मन्तरिक्षाद्दिवमारोहम् दिवो नाकस्य पृष्ठात् स्वर्ज्योतिरगामहम् स्वर्यन्तो नापेक्षन्त आद्याग् रोहन्ति रोदसी यज्ञं ये विश्वतो धारज्ञ सुविद्वाग् सोविते निरे अग्ने प्रेहि प्रथमो देवयतान् चक्षुः देवानामुतमर्त्यानाम् यक्षमाना भृगोभिः सजोषा स्वर्यन्तो यजमाना स्वस्ति नक्तोषा सा समानसा विरोपे धापयेते शिशुमेकज्ञसमीचे द्यावाक्षमा रुक्मा अन्तर्विभाति देवा अग्निं धारयन् द्रविणोदाः अग्नेः सहस्राक्षशतमूर्धन् छतन्ते प्राणाः सहस्रं यानाः
त्वग्साहस्रस्य राय एषिषे तस्मै ते विधेम वाजाय स्वाहा सुपर्णोऽसि गरुत्मान् पृष्ठे पृथिव्यास्येदा भासान्तरिक्षमा प्रणज्योतिष निवमुत्तभानतेजसा दिश उद्रगः आजुह्वानः स्वप्रतेकः पुरस्तादग्ने स्वयोनिमासेदसाधुया अस्मिन् सधस्थे अध्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदत ताग्सवितुर्वरेण्यस्य चित्रामाहं वृणे स्वमतिं विश्वजन्याम् यामस्य कण्वो अदोहत्प्रपेनाग सहस्रधारां पयसा महीङ्गाम् विधेमते परमे जन्मन्नग्न विधेमस्त्वमैरवरे सधस्थे यस्माद्योनेरुदारे धायजेतं व्रत्वे हविग्निषि जुहुरे समिद्धे प्रेद्धो अग्ने दीदिः पुरो नोजस्रय सूर्म्याय वेष्ठा त्वाग्नशश्वन्त उपायन्ति वाजाः अग्नेतमद्याश्वन्नस्त्वमे क्रतुन्न भद्रग्हृदि स्पृशम् हृद्यामात ओहैः चित्तिञ्जुहामि मनसा घृतेन यथा देवा इहागमन् वेदिहोत्रार्ता वृधा पत्ये विश्वस्य भूमानो जुहोमि विश्वकर्मणे विश्वाहादाभ्यज्ञ हविः सप्तते अग्ने समिधः सप्त जिह्वा सप्त ऋषयः सप्त धाम प्रियाणे सप्तहोत्राः सप्त धात्वा यजन्ते सप्तयोनिरापृणस्व घृतेन स्वाहा इच्छमानः तस्मै एतत् भागधेयमिति भागाधेयं प्रेति अयच्छन् एतत् वै अग्नेः अग्निहोत्रमित्यग्निहोत्रम् एतरिहि खलु वै एषः जातः यदिहि सर्वः चितः जाताय एव अस्मै अन्नम् अपीति दधाति सः एनम् प्रीतः प्रीणाति वसीयान् भवति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् एषः गार्हपत्य इति गार्हपत्यः चीयते अथ क्व अस्य आहवणीय इत्याहवणीयः इति असौ आदित्यः इति ब्रूयात् एतस्मिन् हि सर्वाभ्यः देवताभ्यः जुह्वति यः एवं विद्वान् अग्निं छिनुते साक्षादिति साक्षात् एव देवताः रुध्नोति अग्ने यशस्विन् यशसा इमम् अर्पयात् इन्द्रावतीमिति इन्द्रावतीम् अपचितिमित्यपचितिम् इह एति वः अयम् मूर्धा परमेष्ठी सुवर्चा इति सुवर्चा आह सबानानाम् उत्तमश्लोक इत्युत्तमश्लोकः अस्तु भद्रम् पश्यन्तः उपेति सेदुः अग्रे एतपः दीक्षाम् ऋषयः सुवर्विद इति सुवहाविदः ततः क्षत्रम् बलम् ओजः च जातम् तत् अस्मै देवाः अभीसमिति नमन्तु धाता विधातेति विधाता परमा उत सन्दृगिति संदृक् प्रजापतिरिति प्रजापतिः परमेष्ठी विराजेति विराजा स्तोमा आह छन्दागुंसि निविद इति निविदः मे आहुः एतस्मै राष्ट्रम् अभीसमिति नमाम अभ्यावर्तध्वमित्यभि आवर्तध्वम् उपेति मा एति इता साकम् अयम् शास्ता
अधिपतिरित्यधिपतिः वः अस्तु अस्या विज्ञानमिति विज्ञानम् अनुसमितिरभध्वम् इमं पश्चात् अन्विति जीवाथ सर्वे राष्ट्रभृत इति राष्ट्राभृतः एताः उपेति दधाति एषा वै अग्नेः चितिः राष्ट्रभृतिति राष्ट्राभृत तया एव अस्मिन् राष्ट्रं दधाति राष्ट्रम् एव भवति न अस्मात् राष्ट्रं भ्रगंशते यथा वै पुत्रः जातः म्रियते एवं वै एषः म्रियते यस्य अग्निः उख्यः उद्वायतीत्युत्पायति यत् निर्मन्थ्यमिति निःमन्थ्यम् कुर्यात् भ्रातृव्यम् अस्मै जनयेत् सः एव पुनः परीध्य इति परीध्यः स्वात् एव एनं योनेः जनयति न अस्मै भ्रातृव्यं जनयति तमः वै एतं गृह्णाति यस्य अग्निः उख्यः उद्वायतीत्युत्पायति मृत्युः तमः कृष्णं वासः कृष्णाधेनुः दक्षिणा तमसा एव तमः मृत्युम् अपेति हते हिरण्यं ददाति ज्योतिः वै हिरण्यं ज्योतिषा एव तमः अपेति हते अथो इति तेजः वै हिरण्यं तेजः एव आत्मन् धत्ते सुवः न घर्मः स्वाहा असुवः न शुक्रः स्वाहा असुवः न ज्योतिः स्वाहा असुवः न सूर्यः स्वाहा सुवः न सूर्यः स्वाहा अर्कः वै एषः यत् अग्निः असौ आदित्यः अश्वमेध इत्यश्वमेधः यत् एताः आहुतिरित्याहुतिः जुहोति अर्काश्वमेधयोरित्यर्का अश्वमेधयोः एव ज्योतिगंषि समिति दधाति एषः ह तु वै अर्काश्वमेधीत्यर्का अश्वमेधी यस्य एतत् अग्नौ क्रियते आपः वै इदम् अग्रे सलिलम् आसीत् सः एतां प्रजापतिरिति प्रजापतिः प्रथमां चितिम् अपश्यत् ताम् उपेति अधत्ता तत् इयम् अभवत् तं विश्वकर्मेति विश्वकर्मा अब्रवीत् उपेति त्वा एति अयानि इति न इह लोकः अस्ति इति अब्रवीत् सः एतां द्वितीयां चितिम् अपश्यत् ताम् उपेति अधत्ता तत् अन्तरिक्षम् अभवत् सः यज्ञः प्रजापतिमिति प्रजापतिम् अब्रवीत् उपेति त्वा एति अयानि इति न इह लोकः अस्ति इति अब्रवीत् सः विश्वकर्माणमिति विश्वकर्माणम् अब्रवीत् उपेति त्वा एति अयानि इति केन मा उपैष्यसीत्युपैष्यसि इति दिश्याभिः इति अब्रवीत् तं दिश्याभिः उपैदित्युपैत् ताः उपेति अधत्ता ताः दिशः अभवन् सः परमेष्ठी प्रजापतिमिति प्रजापतिम् अब्रवीत् उपेति त्वा एति अयानि इति न इह लोकः अस्ति इति अब्रवीत् सः विश्वकर्माणमिति विश्वकर्माणं च यज्ञं च अब्रवीत् उपेति वा एति अयानि इति न इह लोकः अस्ति इति अब्रूता सः एतां तृतीयां चितिम् अपश्यत् ताम् उपेति अधत्ता तत् असौ अभवत् सः आदित्यः प्रजापतिमिति प्रजापतिम् अब्रवीत् उपेति त्वा एति अयानि इति न इह लोकः अस्ति इति अब्रवीत् सः विश्वकर्माणमिति विश्वकर्माणं च यज्ञं च अब्रवीत् उपेति वा एति अयानि इति न इह लोकः अस्ति इति अब्रूता सः परमेष्ठिनम् अब्रवीत् उपेति त्वा एति अयानि इति केन मा उपैष्यसीत्युपैष्यसि इति लोकं प्रणयेति लोकं प्रणया इति अब्रवीत् तं लोकं प्रणयेति लोकं प्रणया उपैदित्युपैत् तस्मात् अयातयाम्नीत्ययातयाम्नि लोकं प्रणेति लोकं अयातयामेत्ययातयाम आहि असौ आदित्यः तान् ऋषयः अब्रुवन् उपेति वः एति अयाम इति केन नः
उपैष्यथेत्युपैष्यथ इति भूम्ना इति अब्रुवन् तान् द्वाभ्याम् चितीभ्यामिति चितीभ्याम् उपायन्नित्युपायन् सः पञ्चचितीक इति पञ्चचितीकः समिति अपद्यत यः एवं विद्वान् अग्निम् छिनुते भूयान् एव भवति अभीति इमान् लोकान् जयति विदुः एनं देवाः अथो इति एतासाम् एव देवतानां सायुज्यं गच्छति वयः वै यत् अग्निचिदित्यग्निचित् पक्षिणः अश्नीयात् तम् एव अग्निम् अद्यात् आर्तिम् एति ऋच्छेत् संवत्सरमिति संवत्सरम् व्रतं चरेत् संवत्सरमिति संवत्सरम् हि व्रतं न अतीति पशुः वै एषः यत् अग्निः हिनस्ति खलु वै तं पशुः यः एनम् पुरस्तात् प्रत्यञ्चम् उपचरतीत्युपचरति तस्मात् पश्चात् प्राङ् उपचर्य इत्युपचर्यः आत्मनः अहिंसायै तेजः असि तेजः मे यच्छ पृथिवीं यच्छ पृथिव्यै मा पाहि ज्योतिः असि ज्योतिः मे यच्छ अन्तरिक्षं यच्छ अन्तरिक्षात् मा पाहि सुवः असि सुवः मे यच्छ दिवं यच्छ दिवः मा पाहि इति आह एताभिः वै इमे लोकाः विधृता इति विधृताः यत् एताः उपदधातीत्युपदधाति येषां लोकानाम् विधृत्या इति विधृत्यै स्वयमातृन्ना इति स्वयम् आतृन्नाः उपधायेत्युपाधाय हिरण्येष्टका इति हिरण्या इष्टकाः उपेति दधाति इमे वै लोकाः स्वयमातृन्ना इति स्वयम् आतृन्नाः ज्योतिः हिरण्यम् यत् स्वयमातृन्ना इति स्वयम् आतृन्नाः उपधायेत्युपाधाय हिरण्येष्टका इति हिरण्या इष्टकाः उपदधातीत्युपदधाति इमान् एव एताभिः लोकान् ज्योतिष्मतः कुरुते अथो इति एताभिः एव अस्मै इमे लोकाः प्रेति भान्ति याः ते अग्ने सूर्ये रुचः उद्यत इत्युत यतः दिवम् आतन्वन्तीत्या आतन्वन्ति रश्मिभिरिति रश्मिभिः ताभिः सर्वाभिः रुचे जनाय नः कृधियाः वः देवाः सूर्ये रुचः गोषु अश्वेषु याः रुचः इन्द्र अग्नि इति इन्द्र अग्नि ताभिः सर्वाभिः रुचं नः धत्ता बृहस्पते रुचं नः धेहि ब्राह्मणेषु रुचं राजस्विति राजासु नः कृधि रुचं विश्येषु शूद्रेषु मयि धेहि रुचा रुचं द्वेधा वै अग्निं छिक्यानस्य यशः इन्द्रियं गच्छति अग्निं वा आचितम् ईजानं वा आयत् एताः आहुतिरित्याहुतिः जुहोति आत्मन् एव यशः इन्द्रियं धत्ते श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपमगस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने सरसिजमुखी सारस नयने
सफल मनोरथ साधन शुभदे सरसिज मुखी सारस नयने सफल मनोरथ साधन शुभदे सरसिज मुखी सारस नयने सफल मनोरथ साधन शुभदे सरसिज मुखी सारस नयने सफल मनोरथ साधन शुभदे सरसिज मुखी सारस नयने हरिवक्षस्थल स्थिर निवासिनी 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 सुरुचिर मंगल सुख स्वरूपिणी हरिवक्षस्थल स्थिर निवासिनी सुरुचिर मंगल सुख स्वरूपिणी सरसिज मुखी सारस नयने सफल मनोरथ साधन शुभदे सरसिज मुखी सारस नयने भव भय भंजनी भक्त जनावनी भव भय भंजनी भक्त जनावनी भावित निज गुण भव्य प्रदायिनी भव भय भंजनी भक्त जनावनी भावित निज गुण भव्य प्रदायिनी भुवि परदेवते जुहुयात् शान्तिः एव एषा अग्नेः गुप्तिः आत्मनः हविष्कृत इति हविः कृतः वै एषः यः अग्निं छिनुते यथा वै हविः स्कन्दति एवं वै एषः स्कन्दति यः अग्निं छित्त्वा स्त्रियम् उपैतीत्युपएति मैत्रा वरुण्येति मैत्रा वरुण्या आमिक्षया यजेत मैत्रा वरुणतामिति मैत्रा वरुणताम् एव उपेति एति आत्मनः अस्कन्दाय यः वै अग्निं ऋतुस्थामित्युर्तुस्था वेद ऋतुरुरुतुरित्युर्तुः ऋतुः अस्मै कल्पमानः एति प्रतीति एव तिष्ठति संवत्सर इति संवत्सरः वै एषः यत् अग्निः ऋतुस्था इत्युर्तुस्थाः तस्य वसन्तः शिरः ग्रीष्मः दक्षिणः पक्षः वर्षाः पुच्छम् शरत् उत्तर इत्युत्तरः पक्षः ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्त वै शीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ
महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ చేది విడీలు పూని బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు రంగైన విల్జామరలు వీవా మాంగళ్యలీల సొంపగు జవరాలు మాంగళ్యలీల సొంపగు జవరాలు వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ పలుకుల తేనియలోలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా ప్రవల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగ ప్రవల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ రంభాది సతులెల్ల చేరి రంభాది సతులెల్ల చేరి ఎదుట గంభీర గతులను మీరా రంభాది సతులెల్ల చేరి ఎదుట గంభీర గతులను మీరా నటనారంభములను మేలు కోరి నటనారంభములను మేలు కోరి కొలువ అంభోజాక్షుడవు వెంకటేశునొయ్యారి అంభోజాక్షుడవు
వెంకటేశు నొయ్యారి వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగా వచ్చెను అలమేలు మంగ